इदानीं बौद्धिकम् अस्माकं समारोपकार्यक्रमे अधुना बौद्धिकं परिचयः अस्माकं पद्मकुमार महोदयस्य परिचयः सुपरिचितः भवन्तः सर्वे जानन्ति एव तथापि मया किञ्चित् वक्तव्यं। USA संस्कृतभारती संघटनमन्त्री सः यथा श्रीकृष्णः उदासीनवत् अस्मासु तिष्ठति तथैव शक्तिभूतः सः। कार्यकर्तारः यदा कार्यं कुर्वन्ति तेन सह स्पष्टं भवति, व्यक्तं भवति तस्य भक्तिः, देशभक्तिः, संस्कृतौ भक्तिः अपि। तया भक्त्या अस्मान् कार्यकर्तॄन् सर्वदा बध्नाति सः। तादृशजनः अस्माकं समक्षे अस्ति। अस्माकं सौभाग्यम्। इदानीम् आह्वयामः, स्वागतं करोमि। सर्वेषां नमस्कारः। अद्य प्रथममेव अद्य विश्वसंस्कृतदिनमस्ति। तस्मात् विश्वसंस्कृतदिनस्य शुभाशयाः। विश्वसंस्कृतदिनम् इति अस्ति। विश्वसंस्कृतदिनम् इत्युक्ते विश्वे सर्वत्र संस्कृतं भवेत्, तदर्थं वयम् आचरणं कुर्मः। किन्तु विश्वे सर्वत्र संस्कृतं भवितव्यं चेत् प्रथमं मम मुखे संस्कृतं भवेत्। विश्वे संस्कृतं भवेत् इति चिन्तनं सम्यक् एव। तत् कार्यं भवितव्यं। प्रथमं मम मुखे भवेत्, मम जीवने भवेत्, मम गृहे संस्कृतं भवेत्, मम ग्रामे संस्कृतं भवेत्, मम राज्ये संस्कृतं भवेत्, मम राष्ट्रे संस्कृतं भवेत्, तदा विश्वे स्वयमेव संस्कृतम् आगच्छति। तदर्थं प्रथमप्रयत्नः, अस्माकं प्रयत्नः कुतः आरम्भः भवेत्? मत्तः एव प्रयत्नस्य आरम्भः। अहं संस्कृतेन सम्भाषणं करोमि, तद् प्रथमं सोपानमस्ति। हिमालयस्य उपरि यत्र कैलासम् अस्ति तत्र गन्तव्यं। कैलासे विद्यमान शिवस्य दर्शनमेव लक्ष्यं। किन्तु प्रथमं सोपानं कुत्र? प्रथमं सोपानं अधः, प्रथम स्टेप् मध्ये, तदेव संस्कृतेन सम्भाषणम्। अस्माकं जीवने बहूनि कार्याणि अस्माभिः साधनीयानि। अस्माकं भारतीय संस्कृतिः, अस्माकं आर्ष संस्कृतिः, तस्य आनयनं करणीयं, जीवने पालनं करणीयम्। अस्माभिः तस्य प्रचारः करणीयः। तस्य प्रचारार्थं प्रथमं जीवने भवेत्। अस्माकं जीवने तत् भवेत्। जीवनेन एव वयं प्रचारं कर्तुं शक्नुमः। जीवने भवितव्यम् इत्युक्ते प्रथमम् अस्माकं मुखे भवेत्, अस्माकं सम्भाषणे भवेत्। भवन्तः जानीयुः, सोक्रेटिस् इति एकः तत्त्वशास्त्रज्ञः आसीत्। तत्त्वशास्त्रविषये बहु प्रसिद्धः सः। फिलोसफी विषये सर्वत्र अद्य तस्य विषये, तत्त्वशास्त्रविषये पाठयन्ति। यूनिवर्सिटीस् सन्ति, बहूनि पुस्तकानि सन्ति। किन्तु तस्य जीवनकाले सः फिलोसफी विषये, तत्त्वशास्त्रविषये एकमपि पुस्तकं न लिखितवान्। सः एकस्य अपि विद्यालयस्य आरम्भं न कृतवान्। सः एक सर्वकलाशालायाः अपि आरम्भं न कृतवान्। सः किं कृतवान्? समग्र जीवनं सः तस्य तत्त्वशास्त्रस्य विषये वदन् आसीत्। मुखेन, स्वस्य मुखेन सः प्रातःकाले उत्तिष्ठति, गृहतः गच्छति, येन केन सह अपि मिलति, तस्य तत्त्वशास्त्रस्य विषये सः वदति। किञ्चित् समयं सः शृणोति, अनन्तरं सः गच्छति। गच्छतु, सः किमपि चिन्तां न करोति, अन्यस्य समीपं गत्वा वदति। भूमौ यत्र कुत्रापि किञ्चित् उन्नतस्थानं भवति, तत्र स्थित्वा स्वस्य तत्त्वशास्त्रस्य विषये वदति। एवं समग्र जीवने स्वस्य जिह्वया सः सम्भाषणं कुर्वन्, भाषणं कुर्वन् सः स्वस्य तत्त्वशास्त्रस्य प्रचारं कृतवान्। अद्य वयं जानीमः,
तत्त्वशास्त्रम् इति वदति प्रथम तस्य नाम वदति। एवमेव संस्कृतस्य अपि जीवनं करणीयम् इत्युक्ते अस्माकं संस्कृतेः जीवनं करणीयम् इत्युक्ते तस्य जीवनं प्रथमम् अस्माकं जीवने भवेत्। अस्माकं जीवने कथम् आगच्छति? अस्माकं सम्भाषणे आगच्छति। वयं जानीमः रामस्य भक्तः अस्ति आञ्जनेयः अथवा यः कोऽपि एकः भक्तः, सः प्रथमं किं करोति? गुरु समीपतः उपदेशं स्वीकरोति। यदा मन्त्रोपदेशं स्वीकरोति तदानीं केवलं पदमेव, अनन्तरं स्वस्य जीवने समग्रं साधनां करोति। साधनायाः आरम्भं कथं करोति? नामजपं करोति, राम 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 इति वदति। यदा समग्र जीवने राम नाम जप कारणेन सः समग्र जीवनस्य परिवर्तनं करोति, तस्य जीवनस्य तस्य शरीरस्य प्रतिरोमतः यदा रामनाम आगच्छति तदानीं सः राम साक्षात्कारं प्राप्नोति। अस्माकं जीवने अपि एतदेव। वयं संस्कृतकार्यं कुर्मः इति चिन्तनं कुर्मः। यदा संस्कृतमय जीवनं करणीयम् इति चिन्तनं कुर्मः, प्रथमम् अस्माकं सम्भाषणं संस्कृतेन भवेत्। कदा संस्कृतेन सम्भाषणं करणीयं? प्रातःकाले करणीयं वा, सायंकाले करणीयं वा, मध्याह्ने करणीयं वा, कदा करणीयं? सदा, सर्वदा संस्कृतेन सम्भाषणं करणीयं। 24 घण्टाः अपि प्रातरारभ्य सायंकालपर्यन्तम् अहोरात्रम् आदिनं यदा संस्कृतं मुखतः आगच्छति तदा संस्कृतस्य चैतन्यम् आगच्छति। संस्कृतं केवलं पुस्तके जीवनं करोति चेत् चैतन्यं न आगच्छति। संस्कृतं कुत्र अस्ति? ग्रन्थालये अस्ति इति न। ग्रन्थालये अस्ति चेत् प्रयोजनं नास्ति, पुस्तके अस्ति चेत् प्रयोजनं नास्ति, मस्तके अस्ति चेदपि प्रयोजनं नास्ति। जीवने भवेत्, भाषणे भवेत्, उपयोगे भवेत्, चैतन्यं भवेत्, किञ्चित् शक्तिः भवेत्। तत् कथं भवति? अस्मत्सदृशजनानां ये जीवनं कुर्वन्ति तेषां सम्भाषणद्वारा संस्कृते जीवः आगच्छति। कोऽपि वदति इति चिन्तयतु, संस्कृतं कुत्र अस्ति? भारते वयं सर्वत्र शृणुमः संस्कृतं निर्जीवभाषा अस्ति, संस्कृतं न जीवति इति वदामः। वयं संस्कृतभारतीजनाः वदामः मम जीवः अस्ति, मम जीवः यावत् कालपर्यन्तम् अस्ति तावत् कालपर्यन्तं संस्कृतमपि जीवति। कारणं किं? मम मुखे संस्कृतमस्ति, मम जीवने संस्कृतमस्ति। यदा मम जीवने संस्कृतं भवति तदा संस्कृतस्य अपि जीवः आगच्छति। अस्माकं शिबिरमस्ति, अत्र अस्माकं शिबिरस्य लक्ष्यं संस्कृतपाठनम् इति अस्ति। संस्कृते वयं किं पाठयामः? संस्कृतेन किं पाठनीयमस्ति? संस्कृतेन जीवनं पाठयामः वयं किल? अनुभवसमये भवन्तः उक्तवन्तः क्रीडाः संस्कृते, भोजनं संस्कृते, सर्वाणि कार्याणि संस्कृते, रात्रि निद्रा अपि संस्कृते किल? निद्रायां स्वप्नं पश्यामः चेत् संस्कृतेन। तादृशपरिवर्तनं यदा भवति, कारणं किं? वातावरणकारणेन, वातावरणम् इत्युक्ते सराउण्डिङ्ग् कारणेन, अट्मोस्फियर् कारणेन वयं यत्र जीवनं कुर्मः तत् वातावरणकारणेन अस्माकमपि जीवने परिवर्तनम् आगच्छति। एतत् सत्यम्। इतः परम् अस्माकं कारणेन अस्माकं जनानां परिवर्तनम् आगच्छति। इदानीं भिन्नभिन्नप्रदेशतः जनाः सन्ति, चिकागोतः अथवा केनडातः, डिट्रोइट्तः, भिन्नभिन्नप्रदेशतः। यदा वयं गच्छामः, एकैकस्थलं वयं गच्छामः, अस्माकं कारणेन अस्माकं प्रदेशे संस्कृतस्य सुगन्धः भवेत्। तदेव उत्तममनुष्यस्य लक्षणम्। एकपुष्पं यदा विकसति, पुष्पस्य विकासः यदा भवति, पुष्पं परितः किं भवति?
सुगन्धः भवति, सः स्वभावः। यत्र एकैकः उत्तमः जीवनं करोति, एकैकस्य हृदये संस्कृतपुष्पस्य विकासः भवति, तं परितः, तस्य गृहं परितः, तस्य ग्रामं परितः, तस्य देशं परितः संस्कृतस्य सुगन्धः भवेत्, विपरीतं न भवेत्। विपरीतम् इत्युक्ते किम्? परिसरस्य प्रभावः अस्माकम् उपरि न भवेत्। मम प्रभावकारणेन परिसरस्य परिवर्तनम् आगच्छेत्, सः एव धीरः। पश्यतु, स्वामी विवेकानन्दः एकः एव, सः आगतवान्, अमेरिकाम् आगतवान्। अमेरिकाम् आगत्य किं कृतवान् सः? इतः अत्र विद्यमान सर्वसंस्कारं सर्वसंस्कृतिं पठित्वा भारते गत्वा प्रचारं कृतवान् वा? न, सः अत्र आगतवान्, अत्र जीवनं कृतवान्। अद्य पश्यतु, अत्र एकः आश्रमः, चिकागो मध्ये एकः आश्रमः, कति स्थानेषु वेदान्तस्य डिण्डिमनाथस्य प्रचारं कृतवान्, कति स्थानेषु भारतीय संस्कृतेः प्रचारं कृतवान्, कति जनानाम् अन्तरङ्गे परिवर्तनम् आनीतवान्। तस्य प्रधान शिष्य एक सिस्टर् निवेदिता, इतः तत्र गत्वा, इतः भारतदेशं गत्वा स्वयं सः कृतवान् न, सः अपि कृतवान्। तस्य प्रभावकारणेन इतः एका भगिनी भारतं गत्वा भारते समग्र परिवर्तनार्थं प्रयत्नं कृतवती। अस्माकमपि दायित्वम् अस्ति, अस्माकं जीवने अपि अस्माभिः तादृश परिवर्तनम् आनेतव्यम्। एक लघु हास्यकणिका वदति, पूर्वम् एकस्य महिषस्य, महिषः जानाति? महिषा, महिषी किमस्ति अर्थः? बफलो। एक महिषस्य ज्वरः आगतः, महिषस्य ज्वरः। तदा सः यः गृहे अस्ति, महिषपालकः अस्ति, सः वैद्यस्य समीपं गच्छति, महिषवैद्यस्य समीपम्। अनन्तरं महिषवैद्यस्य समीपं पृच्छति किं करणीयं। सः गुलिकां दत्तवान्, 5-6 गुलिकां दत्तवान्। तदा सः वदति, मनुष्यः चेत् गुलिकां गिलति, गुलिका स्थापयति, जलं स्थापयति, गिलति। महिषः गुलिकां गिलति वा? न, गुलिकां न स्वीकरोति। तदा वैद्यः एक उपायं करोति। वैद्यः वदति, भवान् महिषस्य मुखे एक नलिकां स्थापयतु, नलिका पैप्, तत्र एक गुलिकां स्थापयतु, अनन्तरं भवान् फू इति करोतु। तदानीं किं भवति? गुलिका महिषस्य उदरं प्रति गच्छति। एषः महोदयः गृहं गच्छति, गृहं गत्वा नलिकां स्वीकरोति, गुलिकां स्वीकरोति, गुलिका नलिकायां स्थापयति, महिषस्य मुखे स्थापयति। यदा सः फू करोति, पूर्वं महिषः फू कृतवान्, महिषः यदा फू इति कृतवान्, किम् अभवत्? गुलिका तस्य अन्ते गतम्। तादृशं न भवेत्। यदा वयम् अत्र आगतवन्तः, वयम् अत्र जीवनं कुर्मः, एतस्याः संस्कृतेः, अत्रत्य भाषायाः, अत्रत्य जीवनशैल्याः प्रभावः अस्माकम् उपरि न भवेत्। तस्य नाम एव धैर्यम् इति वदति। धैर्यम् आवश्यकम्। धैर्यम् इत्युक्ते अन्यस्य ताडनं कर्तुं न। धैर्यम् इत्युक्ते यत्र कुत्रापि भवतु, तत्र मम स्वत्वं, मम संस्कृतिः, तस्य आनयनार्थम् अस्माकं प्रयत्नः करणीयः। वयं सर्वे मिलित्वा तादृशरीत्या प्रयत्नं कुर्मः चेत् वयं पश्यामः, बहु विदूर्य न, इदानीमेव वयं पश्यामः, बहुत्र जनाः संस्कृतं पठन्ति। अमेरिकायाम् अपि बहुषु स्थानेषु एतादृशवर्गाः चलन्ति। कारणं किं? सर्वे संस्कृतम् इच्छन्ति, अन्तरङ्गे संस्कृतम् अस्ति, पठितुम् इच्छन्ति, किन्तु बहिः न आगच्छति। बहिः आगमनाय किं करणीयं? प्रयत्नः करणीयः, लघु लघु प्रयत्नः करणीयः। यदा बहिरागच्छति, तदानीं तस्य प्रकाशः सर्वत्र गच्छति। यावत् पर्यन्तं
प्रकाशः बहिः न आगच्छति तावत् पर्यन्तं जनाः चिन्तयन्ति संस्कृतं नास्ति, भारतीयसंस्कृतिः नास्ति किल। वयं शृणुमः एकवने एकसिंहः अस्ति इति चिन्तयतु, एका नदी अस्ति, नदी अग्रे एकं वनमस्ति। यदा अस्मिन् पार्श्वे जनाः गच्छन्ति जनाः जानन्ति तत्र सिंहः अस्ति इति। कारणं किम्? सिंहस्य गर्जनं शृणोति, सिंहस्य शब्दं शृणोति। यदा 6 मासपर्यन्तम् एकवर्षपर्यन्तं सिंहस्य गर्जनं न शृणोति, सिंहस्य शब्दं न शृणोति, जनाः किं चिन्तयन्ति? सिंहः नास्ति, सिंहः मृतवान्। सिंहः अस्ति चेत् सिंहस्य गर्जनं भवति। कारणं किं? गर्जनं सिंहस्य स्वभावः, सत्यं? नो चेत् तस्य जीवः नास्ति। एवमेव संस्कृतम् अस्ति चेत्, संस्कृतं जीवति चेत्, संस्कृतजनाः वयं जीवामः चेत्, अस्माकं जीवने भारतीय संस्कृति, संस्कृतस्य संस्कृति, आर्ष संस्कृति अस्ति चेत् अस्माकं जीवने अपि संस्कृतं भवति, अस्माकं सम्भाषणे अपि संस्कृतं भवति, अस्माकं प्रदर्शने अपि। इत्युक्ते यत्र यत्र वयं गच्छामः तत्र सर्वत्र संस्कृतस्य प्रसारः भवेत्। तदर्थम् अस्माभिः संस्कृतेन सम्भाषणं करणीयम्। वयं न कुर्मः इति चिन्तयतु, अन्ये केऽपि न आगत्य न कुर्वन्ति। अस्माकं संस्कृतेः, अस्माकं भाषायाः, अस्माकं ग्रन्थानां रक्षणं करणीयम्। इत्युक्ते अस्माभिः किञ्चित् प्रयत्नः करणीयः। प्रयत्नं विना कर्तुं न शक्नुमः। वयमेव सर्वदा वदामः सुभाषितम्, उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः किल। प्रयत्नः करणीयः। निद्रां करोति चेत् मृगम् आगत्य सिंहस्य मुखे न गच्छति, प्रवेशं न करोति, मां खादतु इति न वदति। केऽपि आगत्य योगप्रचारं न कुर्वन्ति, केऽपि आगत्य भारतीयसंस्कृतेः प्रचारं न कुर्वन्ति, केऽपि आगत्य वैदिकसंस्कृतेः प्रचारं न कुर्वन्ति, अन्ये केऽपि आगत्य आयुर्वेदस्य प्रचारं न कुर्वन्ति। एवं दिवा स्वप्नं न द्रष्टव्यम्। वयं बहुधा वदामः, पश्यतु योगा सर्वत्र अस्ति, सर्वे योगा कुर्वन्ति। यः जयराम महोदयः उक्तवान् किल, यस्मिन् वर्गे योगा विषये पाठितवान् अद्य योगा पाठयति। यम नियम आसन प्राणायाम प्रत्याहार धारण ध्यान समाधि इति अष्टाङ्गयोगः। यम विषये चिन्तनं नास्ति, नियम विषये चिन्तनं नास्ति, केवलम् आसनं पाठयति। एतेन किं प्रयोजनम्? आसनपाठनात् पूर्वं जीवने इन्द्रियनिग्रहः प्राप्तव्यः, मनोनियन्त्रणं प्राप्तव्यं। तदेव यमनियमम्। यमनियमं प्राप्य योग करोति चेत् तस्य जीवनेन उपयोगः भवति। वृथा किमपि बिस्नेस् करोति चेत् प्रयोजनं नास्ति। यत्किमपि मिलति तत् स्वीकृत्य किञ्चित् धनसम्पादनं करणीयम् इति अस्ति चिन्ता। किन्तु भारतीयचिन्तनं तादृशं नास्ति। केवलम् आर्जनम् आर्जनं स्वीकरणं स्वीकरणम् इति न। अस्माकं चिन्तनं कथमासीत्? दानं दानं करणीयं, समर्पणं करणीयं, त्यागः करणीयः। जीवने सन्तोषः आनन्दः त्यागतः आगच्छति। जीवने सन्तोषः समर्पणतः आगच्छति। जीवनस्य सार्थकता दानतः आगच्छति। कदापि आर्जनतः सम्पादनतः स्वीकरणतः केवलम् आनन्दः न आगच्छति। तत् पाठं भारतस्य पाठः अस्ति। तद् अस्माकं ऋषयः पाठितवन्तः। वयं संस्कृतद्वारा, वयं संस्कृतिद्वारा, वयं समग्र प्रपञ्चस्य कृते अस्माकं सन्देशः सः एव। कः सन्देशः? पूर्वं भारतम् एकस्मिन् समये लोकगुरुस्थाने आसीत्।
विश्वस्य प्रपञ्चस्य गुरुस्थाने भारतस्य स्थानमासीत्। कथं? त्यागेन, समर्पणेन, दानेन, स्वस्य जीवनस्य समग्रदानेन अस्माकं सन्यासिनः, अस्माकं ऋषयः, अस्माकं मुनयः ते भारते तादृशजीवनं कृतवन्तः। ते सर्वे कीदृशजीवनं कृतवन्तः? अत्यन्तं सरलं जीवनं किल। बहवः, व्यासः महाभारतं लिखितवान्, वाल्मीकिः रामायणं लिखितवान्, बहवः एतादृश उपनिषदः पुराणानि सर्वं लिखितवन्तः। ते सर्वे वने जीवनं कृतवन्तः। सामान्यतया तत्र विद्यमानफलानि खादितवन्तः अथवा पर्णानि खादितवन्तः, नदीजलं पीतवन्तः, सामान्य कुटीरेषु वासं कृतवन्तः, लघु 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 गृहे, लघु लघु कुटीरे वासं कृतवन्तः। अत्यन्तं सरलं जीवनं, किन्तु चिन्तनम् अत्यन्तम् उदात्तं चिन्तनं, समग्र विश्वस्य कृते चिन्तनं, स्वस्य गृहे कृते न, स्वगृहस्य कृते न, स्वराज्यस्य कृते अपि न, स्वराष्ट्रस्य कृते अपि न। लोकाः समस्ता सुखिनो भवन्तु, कृण्वन्तो विश्वमार्यं। कथम् उक्तवन्तः इति पश्यतु। एकैकवाक्यं प्रपञ्चे विद्यमान सर्वेषां कृते, सर्वजन्तूनां कृते सर्वेषाम् आनन्दः भवतु, सर्वेषां सुखं भवतु इति अन्तरङ्गतः तादृशचिन्तनं कदा आगच्छति? तादृशचिन्तनम् आसीत् संस्कृते। तादृशजीवनं कृतवन्तः संस्कृतस्य जनाः। वयमपि तादृशजीवनं विश्वस्य कृते दातुं प्रयत्नं कुर्मः, विश्वे तादृशजीवनम् आनेतुं प्रयत्नं कुर्मः। तदर्थम् अस्माभिः प्रथमसोपाने प्रथमकार्यं संस्कृतेन सम्भाषणं करणीयम्। यदा संस्कृतेन सम्भाषणं करोति तदेकः लघुविषयः इति न चिन्तयतु। किमस्ति, अहम् इदानीम् आङ्ग्लभाषायां सम्भाषणं करोमि अथवा अन्यभाषायां सम्भाषणं करोमि, तदा एका भाषा संस्कृतं। संस्कृतं केवलम् एका भाषा न, केवलं सम्भाषणार्थम् एका भाषा न। यदा संस्कृतेन सम्भाषणं करोति, यदा स्वतःसिद्धतया संस्कृतेन वदति, बैहार्ट् पठित्वा वदति न, स्वयमेव संस्कृतम् अन्तस्तात् आगच्छति, भवतः अन्तरङ्गे एक अग्निः आगच्छति, भवतः अन्तरङ्गे एक चैतन्यम् आगच्छति। केषां चैतन्यं? भारतस्य परम्परायाः चैतन्यं, वेदपरम्परायाः चैतन्यं, ऋषिपरम्परायाः चैतन्यं, भारतीयसंस्कृतेः चैतन्यं। केवलम् एकवारम् अन्तरङ्गतः यदा संस्कृतम् आगच्छति तदा अस्माकं चिन्तनस्य एव परिवर्तनम् आगच्छति, अस्माकं दृष्टिः एव भिन्नं भवति किल। दृष्टि अनुसृतं सृष्टिः भवति। यदा वयं पश्यामः तदनुसृतं सृष्टिः भवति। एकं शिलाखण्डम् अहं पश्यामि इति चिन्तयतु। अहं किं पश्यामि? एकं बृहत् शिलाखण्डम् इत्येव पश्यामि। एकः शिल्पी यदा एकं शिलाखण्डं पश्यति, सः तत्र किं पश्यति? अतिसुन्दरमूर्तिं पश्यति। तदेव दृष्टि। यदा अस्माकं दृष्टिः भवति तदनुसृतम् अस्माकं सृष्टिः भवति। अस्माभिः चिन्तनीयम्, अहं कथं पश्यामि, मम अन्तरङ्गदर्शनं कथमस्ति, मम जीवनस्य प्रयोजनं किम्? अहम् एतावन्ति वर्षाणि जीवनं कृतवान्। जीवनं किमर्थं? केवलं भोजनार्थं वा? प्रातःकाले उत्तिष्ठामि, भोजनं करोमि, अनन्तरं कार्यालयं गच्छामि, धनसम्पादनं करोमि, प्रत्यागच्छामि, पुनः भोजनं करोमि। कति वर्षेभ्यः करोति एतत् कार्यम्? 10 वयसि अपि, 20 वयसि अपि, 60 वयसि अपि, 70 वयसि अपि एतदेव किं कार्यं? तद् न करणीयमिति अहं न वदामि, किन्तु एकैकमनुष्यस्य अन्तरङ्गे अपि ईश्वरः अस्ति। सर्वेषाम् अन्तरङ्गे भगवतः चैतन्यमस्ति। ईश्वरः समानमेव सृष्टिं कृतवान्, तस्य आविष्कारः करणीयः।
तस्य प्रकटीकरणं करणीयं। तस्य नाम एव स्वातन्त्र्यं। स्वामी विवेकानन्दः वदति, तस्य विद्याभ्यासः इति एकं पुस्तकमस्ति, एजुकेशन् इति एक आङ्ग्लभाषायामपि मिलति। तत् पुस्तकं स्वीकृत्य पठित्वा पश्यतु, विद्याभ्यासः इत्युक्ते पुस्तके विद्यमानं मस्तके स्थापनं न, केवलं पुस्तके विद्यमानं मस्तके स्थापनं चेत् मम अपेक्षया टेप् रिकार्डर् सम्यक् कार्यं करोति, अक्षरं सर्वमपि सम्यक् एव स्थापयति। तत् विद्याभ्यासः इत्युक्ते अन्तरङ्गे विद्यमान सत्त्वस्य आविष्कारः, स्वस्य चैतन्यस्य आविष्कारः। कथं स्वस्य चैतन्यस्य आविष्कारं करोति, कथं स्वस्य सत्त्वस्य आविष्कारं करोति? अस्माभिः अस्माकं संस्कृतेः विषये, अस्माकं परम्परायाः विषये, अस्माकं जीवनशैल्याः विषये अस्माभिः अध्ययनं करणीयं, पठनीयं, श्रवणं, मननं, निदिध्यासनं त्रयमपि श्रोतव्यं। सर्वदा एतादृशशास्त्राणि श्रोतव्यानि, श्रुत्वा मननं करणीयं, तत्रापि समाप्तं न, जीवने पालनं करणीयं। यदा वयं महाभारतं केवलं कथां पठामः चेत् प्रयोजनं न, महाभारतं जीवने भवेत् किल, रामायणं जीवने भवेत्, रामवत् आचरणीयं, न तु रावणवत् इति पठनीयं। तद् न पठामः इति चिन्तयतु, केवलं कथां पठित्वा ओ रामायणम् उत्तमं, महाभारतम् उत्तमं, किं प्रयोजनं? कस्य सर्टिफिकेट् आवश्यकं? वाल्मीकि कृते कस्यापि प्रमाणपत्रं न आवश्यकम्, अथवा व्यासस्य कृते कस्यापि प्रमाणपत्रस्य आवश्यकता नास्ति। मम जीवने अहं किं परिवर्तनम् आनीतवान्, मम जीवनस्य प्रयोजनं किं, तेन मम कारणेन मम भाषायाः, मम संस्कृतेः, मम राष्ट्रस्य, मम विश्वस्य प्रयोजनं किम्? एतत् जीवनमहं प्राप्तवान्। शङ्कराचार्य भगवत्पादेन उक्तं, विवेकचूडामणि प्रथम एतत् मध्ये उक्तवान्, मनुष्यत्वं, मुमुक्षुत्वं, महापुरुष संश्रयः, एतत् त्रयमपि अति कष्टं। मनुष्यजन्म अपि कष्टं, मृदा मनुष्यजन्म न मिलति। बहु जन्म अनन्तरं बहूनि जन्मानि वयं स्वीकृत्य अनन्तरं प्राप्त पुण्यफलेन मनुष्यजन्म भवति। मनुष्यजन्म भवति, मनुष्यः एव व्यवहारः करणीयः। मनुष्यजन्म भवति चेत् अस्माभिः चिन्तनीयम्, एतस्य प्रयोजनं किम्? एकैकेन स्वयं चिन्तनीयं, मम जन्म प्रयोजनं किमस्ति, अहं किं कृतवान्? प्रपञ्चे पश्यतु, किमपि पश्यतु, एकः कोकिलः अस्ति, कोकिलः गायति किल, कोकिलः सम्यक् गायति। कोकिलः किमर्थं गायति? कोकिलः चिन्तयति वा, मम गीतं श्रुत्वा सर्वे जनाः अहम् उत्तमं गायन्ति इति वदतु इति चिन्तयति वा? न, कोकिलस्य स्वभावः सः, कोकिलस्य धर्मः सः। अथवा मयूरः नृत्यं करोति, किमर्थं मयूरः नृत्यं करोति? श्वस्तन दिनपत्रिकायां मम चित्रम् आगच्छतु इति चिन्तयति वा? न, मयूरस्य स्वभावः नृत्यकरणं। नदी प्रवहति, किमर्थं नदी प्रवहति? मम जलं पीत्वा सर्वे मम श्लाघनं कुर्वन्तु इति विचिन्त्य वा? न, प्रवाहः नद्याः धर्मः। वृक्षाः फलानि यच्छन्ति, किमर्थं वृक्षाः फलानि यच्छन्ति? तेषां स्वभावः। गानालापनं कोकिलस्य स्वभावः, नृत्यकरणं मयूरस्य स्वभावः, प्रवाहः नद्याः स्वभावः, दानं वृक्षाणां स्वभावः। मनुष्यस्य अस्माकं धर्मः कः? स्वीकरणं वा? सर्वस्य स्वीकरणं वा? न, मनुष्याणामपि अस्माकमपि धर्मः अस्ति। अस्माभिः चिन्तनीयं, मम जीवनस्य लक्ष्यं किं? भगवान् किमपि एकवस्तु कार्यं विना, किमपि कारणं विना किमपि कार्यं न भवति, किमपि कारणेन एव सृष्टिः अभवत्। तस्मात् एतस्य जीवनस्य एकं लक्ष्यं भवेत्। अहं चिन्तयामि, वयं सर्वे 50 जनाः अत्र आगतवन्तः। कदाचित् ईश्वरः संस्कृतप्रचाराय
संस्कृतेः प्रचाराय अस्माकमेव चयनं कृतवान् स्यात्। भगवान् अस्माकं चयनं कृतवान्, अस्मान् स्वीकृतवान्, भवान् एतत् कार्यं करोतु इति। तत् कार्यम् अस्माभिः अग्रे करणीयम्। मार्गः कः इति सम्पूर्णजीवनं विचिन्त्य न उपवेष्टव्यम्। एकवारं मार्गः पश्यति, मार्गे अग्रे गच्छति। नारदभक्तिसूत्रे वदति, भवान् भगवन्तम् इच्छति, एकं पदं भवान् अग्रे स्थापयतु। एकं पदं यदा अग्रे स्थापयति, भगवान् 10 पदानि समीपम् आगच्छति। किन्तु तत्र अन्य एकः अर्थः अस्ति, भवान् यावत् कालपर्यन्तम् एकं पदम् अग्रे न स्थापयति, भगवान् अपि न चलति। प्रयत्नस्य आरम्भः भवेत्। संस्कृतस्य प्रचारः करणीयः, संस्कृतेः प्रचारः करणीयः, एतादृश जीवनस्य आनयनं करणीयम् इति यदा चिन्तनम् आगच्छति, किञ्चित् किञ्चित् प्रवृत्तिः भवेत्। चाणक्यः वदति, चाणक्यस्य एकं वाक्यमस्ति, बहु प्रसिद्धं वाक्यं, लोके 90% जनाः उत्तमाः, 90% जनाः उत्तमाः, 10% जनाः दुष्टाः, 10% जनाः एव अधमाः। किन्तु यत्र कुत्रापि वयं पश्यामः, दुष्टकार्यमेव पश्यामः। यदा कदापि दिनपत्रिकां पठामः, सर्वम् असमीचीनकार्यमेव पठामः। तस्य कारणमपि चाणक्यः वदति, 90% उत्तमजनाः निष्क्रियाः, क्रियाशीलाः न, 10% असमीचीनजनाः सक्रियाः। पुराणकाले अपि सर्वदा पश्यतु, असुराः ते सर्वदा ध्यानं कुर्वन्ति, तपं कुर्वन्ति, अनन्तरं कलहं कुर्वन्ति। अथवा देवाः सर्वदा सुरां पीत्वा नृत्यं दृष्ट्वा देवलोके सुखेन उपविशन्ति। तदेव पुराणं यदा पठामः, अस्माभिः पठनीयं, प्रयत्नः करणीयः, जीवने किञ्चित् साधनीयं। जीवनं किमर्थमस्ति, किमर्थं जीवामः किल, मध्ये मध्ये चिन्तनीयं किल। एक सुभाषितमस्ति संस्कृते, आहार निद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणाम्। आहारं करोति मनुष्यः अपि करोति, पशुः अपि करोति। निद्रा मनुष्यः अपि करोति, पशुः अपि करोति। भयं यदा भयं भवति, मनुष्यस्य अपि भवति, तस्य अपि भवति। नेक्स्ट जनरेशन उत्पादनं मनुष्यः अपि करोति, पशुः अपि करोति। तदर्थं PhD आवश्यकं किल, सर्वे कुर्वन्ति एतत्। कस्मिन् विषये पठन्ति जनाः, मनुष्यस्य विशेषः कः? ऋषिः पृष्टवान्, मनुष्यस्य एतत् सर्वं सामान्यं, मनुष्यस्य वैशिष्ट्यं किम्? मनुष्यस्य वैशिष्ट्यमस्ति धर्म आचरणं। स्वस्य धर्मस्य आचरणं करणीयं। स्वधर्मः कः इति चिन्तनं करणीयं। मम कर्तव्यं किं, मम ड्यूटी, मम धर्मः कः, मया किं करणीयं, मम जीवनस्य प्रयोजनं किं? 100 प्रश्नाः स्युः अन्तरङ्गे, सर्वदा अन्य प्रश्नाः न। मम सुखं नास्ति, मम तद्, मम एतत् दुःखं भवतु नाम, दुःखं कस्य नास्ति लोके, सर्वेषां दुःखमस्ति। यस्य कस्यापि यावद् वा धनं सम्पादयतु, दुःखं भवति एव। तस्य स्तरे तस्य दुःखं भवति। जीवने यदा दृष्टि परिवर्तयति, यदा अस्माकं चिन्तनस्य परिवर्तनं करोति, मम जीवनम् एतदर्थं न, मम जीवनेन अन्यस्य प्रयोजनं भवेत् किल। वयं पश्यामः, विवेकानन्दसदृशजनाः, कति जनाः तेषां जीवनकारणेन अन्य कति जनानां प्रयोजनमस्ति, अन्य कति जनाः आनन्दम् अनुभवन्ति, अन्य कति जनानां दुःखं गच्छति। अस्माकमपि कारणेन, अस्माकं जीवनकारणेन, अस्माकं परिश्रमकारणेन, अस्माकं समर्पणकारणेन, अस्माकं त्यागकारणेन अन्येषाम् आनन्दः भवेत्। वयम् अमेरिकायां जीवनं कुर्मः, प्रयोजनं किम् अस्माभिः चिन्तनीयम्। अहम् ईश्वरनिश्चितकारणेन अमेरिकाम् आगतवान्, अहम् अत्र कार्यं करोमि,
न्यूनातिन्यूनं मम गृहं परितः अथवा यत्र अहमस्मि मां परितः 10 जनानां मस्तकेन 10 जनानां हृदये अहं संस्कृतं स्थापयामि। मस्तके स्थापयति चेत् अहङ्कारः भवति, अहं जानामि इति, तस्य आवश्यकता नास्ति। हृदये 10 जनानां हृदये संस्कृतं पठामि, अहं संस्कृतस्य प्रचारं करोमि, संस्कृतकार्यं करोमि इति तस्य अन्तरङ्गे एकदीपस्य ज्वालनं करोतु। उपनिषत् मध्ये वदति चरैवेति चरैवेति, चरैवेति इत्युक्ते चलतु, कुत्रापि न तिष्ठतु, सर्वदा यत्र तिष्ठति यत्र चलनं नास्ति तत्र मलिनं भवति किल। नदी अस्ति, नदी जलं शुद्धम् अस्ति, कारणं किं? गंगा नदी पश्यतु, शुद्धं जलमस्ति, कारणं प्रवाहः। किन्तु किञ्चित् कालं यदा प्रवाहः नास्ति, प्रवाहस्य विरोधं यदा करोति तद् जलं किं भवति? मलिनं भवति। जीवने अपि सर्वदा अपि चलनीयं, सर्वदा अपि किमपि कार्यं करणीयं। समग्र जीवने कर्मयोगरूपेण कर्म कृत्वा मनःशुद्धिः भवेत्। यदा मनःशुद्धिः भवति तदानीं ज्ञानं स्वयमेव भवति, तदानीम् आत्मनि ज्ञानप्रकाशः भवति, कारणं तत्र अस्ति ज्ञानं। ज्ञानं कुतश्चित् न आनयति किल। अस्माकं सर्व उपनिषत्सु वेदे सर्वत्र वदन्ति ज्ञानं कुतश्चित् न आगच्छति। ज्ञानं कुत्र अस्ति? अन्तरङ्गे अस्ति ज्ञानं, किन्तु तस्य आविष्कारः कथं भवति, ज्ञानस्य अनुभवः कथं भवति? यदा मनःशुद्धिः भवति, यदा मनः शुद्धं भवति तदा स्वयमेव ज्ञानस्य प्रकाशः बहिरागच्छति। तदर्थम् अस्माभिः तादृशं जीवनं करणीयं। तादृशजीवनं कर्तुं संस्कृतसम्भाषणं तस्य प्रथमं सोपानं भवेत्। प्रथमसोपानमेतत्। इतः आरभ्य वयं संस्कृतेन सम्भाषणं कुर्मः। इदानीं वयं 5-6 वाक्यानि जानीमः, किन्तु किञ्चित् समयानन्तरं वयं यदा निरन्तरं वदामः, अस्माकं मुखतः यदा हिमालयतः गंगा नदी प्रवहति एतादृश निरर्गलतया संस्कृतम् आगच्छति। अग्रिमवर्षे यदा वयं गंगोत्री शिबिरम् आगच्छामः, वयं सर्वे अपि अत्र आगत्य निरर्गलतया संस्कृतेन सम्भाषणं कुर्मः। अन्तरङ्गे संस्कृतस्य सुगन्धः यदा भविष्यति, भवतां 50 गृहाणां 50 स्थानेषु संस्कृतस्य यदा प्रचारः भवति, स्वयमेव अस्माकं संस्कृतभाषायाः, भारतीयसंस्कृतेः प्रचारः भविष्यति। तदर्थम् अन्यत् किमपि करणीयं नास्ति। स्वयं स्वस्य मुखे, स्वस्य जीवने, स्वस्य भाषणे, स्वस्य प्रतिदिनजीवने वयम् आनयामः, स्वगृहे आनयामः, स्वपरिसरे आनयामः। स्वयमेव संस्कृतं विश्वे सर्वत्र भवति। एतत् केवलं मम स्वप्नं न। अहं 30 वर्षेभ्यः पूर्वम् अहं दृष्टवान्। 30 वर्षपूर्वं संस्कृतेन सम्भाषणं करोति इत्युक्ते आश्चर्यस्य विषयः आसीत्, अद्भुतविषयः आसीत्। यदा अहं केरलेषु मम जन्मस्थाने आसम्, यदा अहं कालेज् मध्ये पठामि स्म, तदानीं संस्कृतेन सम्भाषणम् इत्युक्ते जनानां बहु आश्चर्यं। समग्र केरळे तस्मिन् समये 5-6 जनाः, अङ्गुलीगणनीयाः जनाः एव संस्कृतेन सम्भाषणं कुर्वन्ति स्म। तदपि तेषां सम्भाषणं कथं भवति? बहु कठिनभाषा, कोऽपि अर्थं न अवगच्छति। सर्वे वदन्ति ओ पण्डिताः, महापण्डिताः, कारणं किम्? अहम् अर्थं न अवगतवान्। किन्तु अहं पश्यामि 30 वर्ष संस्कृतभारत्याः प्रयत्नः, यदा कृष्णशास्त्री महोदयः, जनार्दन महोदयः, तादृश केचन युवकाः चिन्तितवन्तः, मम जीवनस्य एकं कार्यम् आवश्यकं, मम जीवनस्य एकं लक्ष्यं भवेत्, वयं संस्कृतस्य प्रचरणमेव अस्माकं कार्यम् इति चिन्तयामः। ते किञ्चित् प्रयत्नं कृतवन्तः। 30 वर्ष अभ्यन्तरे समग्र भारते इदानीं लक्षशः जनाः संस्कृतेन सम्भाषणं कुर्वन्ति। सरलतया लक्षशः जनाः। कथं? पश्यतु, द्वित्रियुवकानां मनसि विद्यमान एकं स्वप्नं,
मनसि विद्यमान स्वप्नं साक्षात्कर्तुम् अस्माभिः प्रयत्नः करणीयः। स्वप्नं दृष्ट्वा सर्वदा निद्रां करोति चेत् लाचचूर्णविक्रयणस्य कथा अस्ति किल संस्कृते। लाचचूर्णविक्रयस्य कथा जानाति किल? इदानीं समयः भवतु। लाचचूर्णम् इत्युक्ते किं? लाचः किमपि चूर्णम् इति चिन्तयतु। एकः बालकः तस्य चूर्णस्य विक्रयणं करोति स्म। एकघटे चूर्णं स्थापयित्वा सर्वत्र गत्वा विक्रयणं करोति। एकदिने सः न उत्तिष्ठति। तस्य मञ्चः अस्ति, यत्र शयनं करोति तद् मञ्चस्य उपरि घटमेव स्थापितमस्ति। सः तत्रैव शयनं कुर्वन् स्वप्नं पश्यति। अहं शीघ्रम् उत्तिष्ठामि, न उत्थितवान्, स्वप्नमेव। अहं शीघ्रम् उत्तिष्ठामि, अनन्तरं चूर्णविक्रयणार्थं गच्छामि। सर्वत्र गत्वा अहं चूर्णविक्रयणं करोमि। चूर्णविक्रयणेन अहं धनं प्राप्नोमि। धनेन अहम् एक अजं क्रीणामि। अजं क्रीणामि। वर्षाणि अजपालनं करोमि। बह्व्यः अजाः यदा भवन्ति अहम् एक धेनुं क्रीणामि। धेनुपालनं करोमि। बहु धेनु यदा भवति, एकस्मिन् दिने महाराजा एतेन मार्गेण गच्छति। पूर्वकाले धनिकः इत्युक्ते धेनु सन्ति चेत् धनिकः। इदानीं बेङ्क् डेपोसिट् मध्ये, स्विस् बेङ्क् मध्ये अस्ति चेत् धनिकः। तादृशं न आसीत्। पूर्वकाले कति धेनवः सन्ति इति पश्यति। तदा एषः चिन्तयति, मम गृहे बह्व्यः धेनवः सन्ति। महाराजा यदा पश्यति सः वदति, ओ मम पुत्रीं भवतः कृते ददामि। तदा अहं कः भवामि? अर्धराज्यस्य राजा। अहं राजा भवामि। अहं राजा, मम पत्नी राज्ञी। वयं सुखेन जीवनं कुर्मः। तदा अस्माकम् अपत्यानि पुत्राणि भवन्ति। यदा मम पुत्रः किञ्चित् दूरे क्रीडति, अहं तदानीं सुखासने उपविशामि, इसी चेर् मध्ये एवम् उपविशामि। किञ्चित् दूरे मम पुत्रः क्रीडति। क्रीडन् सः एक गर्तमस्ति, तत्र पतति। अहं मम पत्नीं वदामि, स्वीकरोतु इति वदामि, किन्तु मूर्खः सः न शृणोति। अहं पादेन एकं ताडनं तस्याः कृते ददामि। एकं ताडनं दत्तवान्, लाचचूर्णं भूम्, सर्वं सम्पूर्ण शरीरे पतति। चूर्णमपि नास्ति, अजः अपि नास्ति, धेनु अपि नास्ति, गजः अपि नास्ति, पत्नी अपि नास्ति, किमपि नास्ति। तादृशं दिवा स्वप्नं पश्यति चेत् प्रयोजनं न। अस्माभिः अस्माकं जीवने परिवर्तनमाने, अन्य कोऽपि करोति न। संस्कृतकार्यं कः करोति? गोविन्दमहोदय करोतु न। संस्कृतकार्यं कः करोति? अहं करोमि इति उत्तरं। कः संस्कृतेन सम्भाषणं करोति? अहं करोमि। अन्य करोति वा न वा मम प्रश्नः नास्ति। अहम् आरम्भं करोमि। आरम्भः तु मत्तः। तादृश आत्मविश्वासः, आत्मधैर्यं यदा भवति तदानीं समग्रप्रपञ्चं वयं भिन्नं स्रष्टुं शक्नुमः। वयं पठितवन्तः, नूतनस्वर्गमेव सृष्टं कृतवान् कः? विश्वामित्रः। विश्वामित्रस्य सङ्कल्पशक्तिः, विश्वामित्रस्य इच्छाशक्ति, एकप्रपञ्चे एक एव स्वर्गः भवति। नूतनस्वर्गम् इत्युक्ते नूतनविश्वमेव स्रष्टव्यम्। तादृशं कार्यं संस्कृतमयं जगत् वयं कर्तुं शक्नुमः। सर्वत्र संस्कृतसम्भाषणं भवेत्। इदानीं कदाचित् आश्चर्यम् इति वयं चिन्तयामः, अद्भुतम् इति चिन्तयामः, किन्तु किमपि अद्भुतं न, किमपि आश्चर्यं न। ये प्रयत्नं कुर्वन्ति तेषां समीपे सर्वं साध्यम्। ये जीवने किञ्चित् समर्पणं कुर्वन्ति, ये जीवने किञ्चित् प्रयत्नं कुर्वन्ति, ये जीवने साधनां कुर्वन्ति, ते ईश्वरस्य साक्षात्कारं प्राप्नुवन्ति। येषां जीवने साधना अस्ति, येषां जीवने समर्पणमस्ति, येषां जीवने त्यागः अस्ति, येषां जीवने समग्रतया सर्वदा चलनमस्ति, यदा उपनिषत् मध्ये उक्तं चरयेति चरयेति इति, तादृशं कः जीवनं करोति तस्य जीवनकारणेन प्रपञ्चे सर्वत्रापि प्रकाशः भवति। प्रपञ्चे सर्वत्रापि प्रकाशं वयम् आनेतुं शक्नुमः। अस्माकं हस्ते एकः दीपः अस्ति इति चिन्तयतु।
दीपं स्वीकृत्य वयं गच्छामः दीपं स्वीकृत्य यत्र यत्र गच्छामि सर्वत्रापि प्रकाशः भवति अन्यत् किमपि करणीयं नास्ति भवान् संस्कृतेन वदतु संस्कृतं पाठयतु संस्कृतिमय जीवनं करोतु भवान् यत्र चलतु भवान् सञ्चरतु सर्वदा यत्र यत्र भवान् गच्छति तत्र किम् आगच्छति संस्कृतम् आगच्छति संस्कृति आगच्छति तदर्थम् अस्माभिः सर्वैः प्रयत्नः करणीयः अद्य विश्व संस्कृत दिने तादृश एक प्रयत्नं तादृश एक व्रतं वयं सर्वे मिलित्वा स्वीकुर्मः व्रतं किं संस्कृतेन सम्भाषण व्रतं संस्कृतमय जीवन व्रतं सांस्कृतिक जीवन व्रतं तद् आनेतुं वयं प्रयत्नं कुर्मः अस्माकं कारणेन ईश्वरस्य इच्छया समग्र प्रपञ्चे विश्वे संस्कृतस्य प्रसारः भवेत् अद्य 39 चिन्तयामि 39 देशेषु संस्कृतस्य प्रचारः अस्ति वयं किञ्चित् प्रयत्नं कुर्मः समग्र अमेरिका मध्ये वयं संस्कृतम् आनेतुं शक्नुमः संस्कृत सम्भाषणम् आनेतुं शक्नुमः भारतीय संस्कृतिम् आनेतुं शक्नुमः सांस्कृतिक जीवनम् आनेतुं शक्नुमः ह्यः गणेश महोदयः उक्तवान् किल प्रश्नस्य उत्तररूपेण किं करणीयम् अत्र एवम् अस्ति अस्माभिः किं कर्तुं शक्यते जीवने संस्कृतम् आनयतु जीवने संस्कृतिम् आनयतु जीवने तस्य पालनं करोतु मुखे संस्कृतं जीवने संस्कृतं यदा वयम् आनयामः स्वयमेव अस्माकं संस्कृतिः आगच्छति समग्र प्रदेशे तस्य प्रकाशः भवति पूर्वकाले यदा अस्माकं राष्ट्रं यदा अस्माकं भारतं यदा अस्माकं संस्कृति भारतीय संस्कृति विश्वे सर्वत्र आसीत् प्रपञ्चे सर्वत्र आसीत् सा संस्कृति पुनः अपि प्रपञ्चे सर्वत्र भवेत् हिमालयस्य उत्तुंग शृंगे रत्नखचित सिंहासने भारत माता भारतीय संस्कृति उपविश्य भारतस्य त्यागस्य समर्पणस्य काषाय ध्वजः उड्डायमानः भवतु तदर्थम् अस्माभिः सर्वैः अस्माकम् अन्तरङ्गे तस्याः संस्कृतेः बिन्दु तस्याः संस्कृतेः बीजम् अद्य वपनं करणीयम् इति विश्व संस्कृत दिने भवतां सर्वेषां पुरतः प्रणम्य विनयेन प्रार्थनया समर्प्य अहं विरमामि जयतु संस्कृतं जयतु मनुकुलम्।